न मन्त्रम् नो यन्त्रम् तदपि च न जाने स्तुतिमहो न चाह्वानम् ध्यानम् तदपि च न जाने स्तुतिकथाः न जाने मुद्रास्ते तदपि च न जाने विलपनम् परम् जाने मातः त्वदनुसरणम् क्लेशहरणम् विधेरज्ञानेन द्रविणविरहेणालसतया विधेयाशक्यत्वात् तव चरणयोर्याच्युतिरपूत् तदेतत् जननि सकलोद्धारिणि शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति पृथिव्याम् पुत्रास्ते जननि बहवः सन्ति सरलाः परम् तेषाम् मध्ये विरलतरलोऽहम् तव सुतः मदीयोऽयम् त्यागः समुचितमिदम् नो तव शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति जगन्मातर्मातः तव चरणसेवानरचिता नवादत्तम् देवी द्रविणमपि भूयस्तव मया तथापि त्वम् स्नेहम् यत्र कुरुषे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति परित्यक्ता देवा विविधविधिसेवाकुलतया मया पञ्चासीते रधिकमपनीते तु वयसि इदानीम् चेन्मातः तव यदि कृपानापि भविता शरणम् स्वपाको जल्पाको भवति मधुपाकोपमगिरा निराटङ्को रङ्को विहरति चिरं कोटिकनकैः तवा पर्णे कर्णे विशति मनुवर्णे फलमिदम् जनः को जानीते जननि जपनीयं जपविधौ भस्मालेपो गरणमशनम् दिक्पटधरो जटाधारी कण्ठे भुजगपतिहारी पशुपतिः भूतेशो, भजति जगदीशैकपदवी भवानि त्वत्पाणिग्रहण परिपाटीफलमिदम् न मोक्षस्याकाङ्क्षा न च विभवाञ्छापि न च मे न विज्ञानापेक्षा सुखेच्छापि न पुनः अत सम्याचे जननि जननम् यातु मम वै मृडाणि रुद्राणि शिव शिव भवानीति जपतः नाराधितासि विधिना विविधोपचारैः किम् सूक्ष्मचिन्तनपरैः न कृतं वचोभिः स्यामे त्वमेव यदि किञ्चन धत्से कृपामुचितमम्ब परम् तव इव वा त्वदीयम् करोमि दुर्गे करुणार्णवे शिवे नैतच्छटत्वं मम भावयेधाः धाः क्षुधा कृशार्ता जननीं स्मरन्ति जगदम्बविचित्रमत्र किम् परिपूर्णा करुणास्ति चेन्मयि अपराधपरम् न हि माता समुपेक्षिते सुतम् मत्समः पातकी नास्ति पापघ्नि एवं ज्ञात्वा महादेवी यथा योग्यं तथा कुरु